प्रिय शिक्षार्थीन, राष्ट्रीय मुक्त विद्यालय शिक्षा संस्थान से स्टूडियो मध्ये अहम डॉक्टर विजेंद्र सिंह अत्र भवतां स्वागतं करोमि। प्रिय शिक्षार्थीन, अद्य अस्माकं पाठ अस्ति जीवन संदेशः। भवतां सर्वेषां संस्कृत पद्य साहित्यं प्रति अनुरागं दृष्ट्वा अस्माभिः उच्चतर माध्यमिक स्तरे संस्कृत विषयस्य जीवन संदेशः इति पाठम् आदृत्य परिचर्चा क्रियते। मानवः प्राणीषु श्रेष्ठः, मानवेषु अपि ते एव धन्यः ये सदाचारेण जीवनं यापयन्ति। सत् आचारः अथवा सताम् आचारः एव सदाचारः भवति। सदाचरणस्य पालनाय विशेषः व्यवहारः अपेक्षितः भवति। सदाचारस्य नियमः एव नीतिः इति नाम्ना ज्ञायन्ते। नीतिपूर्वकम् आचरणेन अस्माकं जीवनं सुखमयं भवति। मानवस्य जीवने गुणानां महत्त्वम् अस्ति। अस्माकं भोजनं शुद्धं भवेत्, शुद्धभोजनेन मनः शुद्धं भवति, क्रोधस्य भावना साम्यति, वयं सुमधुरां वाणीं वदेम, अतिथेः आदरं कुर्याम, शास्त्राणाम् अध्ययनं कुर्याम, सन्तोषं धारयेम, धनं प्रति लुब्धा भूत्वा पापं न आचरेम इत्येव अस्माकं वेदादिग्रन्थानाम् उपदेशः। प्रथमं श्लोकमस्ति, पूजितं ह्यस्नं नित्यं बलम् ऊर्जं च यच्छति, अपूजितं तु तद्भुक्तम् उभयं नाशयेदिदं। सन्दर्भः, अयं श्लोकः मनुस्मृतिः इति ग्रन्थात् उद्धृतः। अस्य श्लोकस्य पदच्छेदः, पूजितं हि अस्नं नित्यं बलम् ऊर्जं च यच्छति, अपूजितं तु तद्भुक्तम् उभयं नाशयेत् इदम्। अन्वयः, पूजितं हि अस्नं नित्यं बलम् ऊर्जं च यच्छति, तत् अपूजितं भुक्तं तु इदम् उभयं नाशयेत्। व्याख्या, कीदृशं भोजनं हितं भवेत्? अस्मिन् पद्ये पठामः, पूजितं ह्यस्नं नित्यं बलम् ऊर्जं च यच्छति। नित्यं पूजितम् अस्नं किं यच्छति? बलम् ऊर्जं च यच्छति। कथं यच्छति? यदि वयम् आदरेण प्रसन्नमनसा रुक्षं शुष्कमपि भोजनं भक्षयेम, तद्भोजनम् अस्मभ्यं शक्तिं यच्छति। किन्तु यदि अनादरेण स्वादिष्टं भोजनम् अपि भक्षयेम, तद्भोजनं वृथा एव जायते। अपूजितम् अस्नं किं कुर्यात्? अपूजितम् अस्नं बलम् ऊर्जं च नाशयेत्। अनेन भोजनेन शरीरे विकाराः जायन्ते। भोजनम् आहारशुद्धौ सत्त्वसंशुद्धिः, अर्थात् आहार की शुद्धि होने पर ही मन पवित्र होता है, ऐसा शास्त्रों में कहा जाता है। अस्य श्लोकस्य भावार्थः अस्ति, सम्मानेन भक्षितं रुक्षं रसहीनम् अपि अन्नं स्फूर्तिं शक्तिं च यच्छति, किन्तु अनादरेण खादितं भोजनं शरीरस्य बलं वीर्यं च नाशयति। इदानीम् एवमेव मनुना विरचितं द्वितीयं श्लोकम् अवगच्छामः। द्वितीयं श्लोकम् अस्ति, अक्रोधेन जयेत क्रोधम्, असाधुं साधुना जयेत्, जयेत कदर्यं दानेन, जयेत कदर्यं दानेन, जयेत सत्येन चान्द्रितम्। पदच्छेदः, अक्रोधेन जयेत क्रोधम्, असाधुं साधुना जयेत, जयेत कदर्यं दानेन, जयेत सत्येन च अन्द्रितम्। क्रोधम् अक्रोधेन जयेत्। क्रोधं कथं जयेत्? अक्रोधेन क्रोधं जयेत्, सौम्येन सद्व्यवहारेण क्रोधं जयेत्। यदि कश्चित् भवते क्रोधं दर्शयति, तस्मै क्रोधः न कर्तव्यः, शान्तव्यवहारेण तस्य क्रोधः शमयितव्यः। कदर्यं दानेन जयेत्। कदर्यं कथं जयेत्? कदर्यम् अर्थात् कृपणं दानेन जयेत्। कृपणः जनः संसारे केवलं सङ्ग्रहं करोति, न तु किञ्चित् कस्मैश्चित् ददाति। अयं तु जीवने नकारात्मकः भावः। अयं भावः अपि शत्रुः मानवानां। कृपणताभावं दानं दत्त्वा दूरीकुर्यात्। अनृतं सत्येन जयेत् च। अनृतं केन जयेत्? अनृतं सत्येन जयेत्। सत्यम् एव नित्यं, सत्यस्य एव सदा जयः भवति। अत एव कथ्यते, सत्यमेव जयते नानृतं। सत्यस्य विषये महाभारते कथितं, नास्ति सत्यात् परं दानं, नास्ति सत्यात् परं तपः। तैतिरीय उपनिषदि अपि कथितं, सत्यान् न प्रमदितव्यम्। भावार्थः, कोपं शान्तभावनया, दुष्टं सद्भावनया, कृपणं दानेन,
असत्यं च सत्येन जयेत् इत्येवं नीतिः। इदानीं तृतीयं श्लोकं पठामः। जानीमः च सतां पार्श्वे किं भवति। तृणानि भूमिरुद्गं वाक्चतुर्थी च सुनृता एतान्यपि सतां गेहे नोच्छिद्यन्ते कदाचन। पदच्छेदः। तृणानि भूमिः उदकं वाक्चतुर्थी च सुनृता एतानि अपि सतां गेहे न उच्छिद्यन्ते। अन्वयः। तृणानि भूमिः उदकं चतुर्थी च सुनृता वाक् एतानि अर्थात् चत्वारि अपि सतां गेहे कदाचन न उच्छिद्यन्ते। व्याख्या। तृणानि भूमिः उदकं नोच्छिद्यन्ते कदाचन सतां गेहे कति वस्तूनि न उच्छिद्यन्ते अर्थात् समाप्तानि भवन्ति। चत्वारि वस्तूनि। कानि कानि तानि? तृणानि भूमिः उदकं मधुरं वाक् च। कानि तृणानि? तृणानि अर्थात् कुशनिर्मितम् आसनं। सज्जनाः आदरेण कुश आसनं दत्त्वा अतिथीनां सम्मानं कुर्वन्ति। पुनः किं? भूमिः। अतिथीनां कृते सज्जनानां गृहे कदापि स्थानस्य आश्रयस्य वा अभावः न भवति। पुनः किम्? उदकं। जलमेव जीवनं। सज्जनाः जलं दत्त्वा अभ्यागतानां पिपासां शमयित्वा तेषाम् आदरं कुर्वन्ति। चतुर्थी किं? सुनृता वाक्। प्रियं सत्यं च वचनं। सज्जनाः अतिथीनां मानं प्रेम्णा उदित्वा प्रेमवत्सा तेषाम् आदरं कुर्वन्ति। भावार्थ एवम् अस्ति। शतां गेहेषु धनं भवेत् न वा भवेत्, किन्तु तेषां गेहेषु आसनस्य स्थानस्य जलस्य मधुरवाचः च कदापि अभावः न भवति। भारतीयसंस्कृतौ अतिथिदेवो भव इति मन्यते। अतः सज्जनैः अतिथिदेवतावत् पूजनीयः भवति। प्रियशिक्षार्थिन्, अत्र प्रथम एकांशे आगतानां व्याकरणबिन्दूनां विषये अत्र परिचर्चा अहं करोमि। अत्र आगताः व्याकरणबिन्दवः एवं सन्ति। अत्र संयोगः कुत्र, सन्धिः च कुत्र इति ज्ञायताम्। संयोगे वर्णाः अन्यवर्णैः सह संयुज्यन्ते, तत्र कश्चन विकारः न भवति, असौ वर्णसंयोगः इति कथ्यते। किन्तु यदि पूर्वपदस्य अन्तिमवर्णः उत्तरपदस्य पूर्ववर्णेन सह मिलति, तत्र किञ्चित् परिवर्तनं च भवति, तदा तत् सन्धि इति कथ्यते। यथा ह्यश्नं हि धन अश्नं, अत्र सन्धिः अस्ति। तद् भुक्तम् उभयं, तत् धन भुक्तं, सन्धिः। भुक्तम् उभयं संयोगः। बलम् ऊर्जं, बलं धन ऊर्जं संयोगः। नाशयेदिदं, नाशयेत् धन इदं, सन्धिः। एवमेव विपरीतार्थकः शब्दः यथा सुनृता, अस्य विपरीतार्थकः शब्दः अस्ति अनृता। एवमेव सतां दुर्जनानां, पूजितम् अपूजितम्, अश्नम् अनश्नम्, भुक्तम् अभुक्तम्, यच्छति नाशयति। सन्धिः। सन्धिः वर्णानां परस्परमेलनेन ये विकाराः भवन्ति ते सन्धिः इति उच्यन्ते। सन्धिकरणाय प्रथमशब्दस्य अन्तिमः वर्णः द्वितीयशब्दस्य प्रथमेन वर्णेन सह मिल्यते, अतः द्वयोः वर्णयोः योगः एव सन्धिः। सन्धीनां त्रयः भेदाः। स्वरसन्धिः यथा च धन अनृतं, चानृतं। व्यञ्जनसन्धिः यथा प्रसीदेत् धन च, प्रसीदेत् च, प्रसीदेत् च। विसर्गसन्धिः भूमिः धन उदकं, भूमिरुदकं। स्वरसन्धेः भेदः। दीर्घसन्धिः गुणसन्धिः, वृद्धिसन्धिः, यणसन्धिः, अयादिसन्धिः इति स्वरसन्धेः भेदाः सन्ति। अत्र वयं दीर्घसन्धिविषये पठामः। दीर्घसन्धिः इत्यस्य सूत्रमस्ति अकः सवर्णे दीर्घः। अत्र चतुर्भिः प्रकारैः सन्धिः जायते। प्रथमं प्रकारमस्ति अ या आ, धन अ या आ यदि भवेत् तर्हि आ इत्येव भवति। यथा च धन अनृतं, चानृतं। विवेक धन आनन्दः, विवेकानन्दः। एवमेव उ या ऊ, धन उ या ऊ, उभाभ्याम् ऊ इत्येव भवति। यथा
विष्णुधन उदय विष्णुदय मधु धन उर्मि मधुर्मि एवमेव ई या ई धन ई या ई अत्र ई इत्येव भवति यथा रजनी धन ईशः रजनीशः हरि धन इच्छा हरिच्छा एवमेव री या री धन री या री इत्यत्र री इत्येव भवति यथा होत्री धन ऋकारः होत्रीकारः पित्री धन ऋणं पितॄणम् अग्रिमः श्लोकः अस्ति संतोषामृत तृप्तानां यत् सुखं शांत चेतसां कुतस्तद्धन लुब्धानां इतश्चेतश्च धावतां पदच्छेदः संतोषादमृत तृप्तानां यत् सुखं शांत चेतसां कुतः पदधन लुब्धानां इतः च धावतां अन्वयः संतोषामृत तृप्तानां शांत चेतसां यत् सुखं भवति तत् सुखं इतः च धावतां धन लुब्धानां कुतः व्याख्या संतोषामृत तृप्तानां यत् सुखं शांत चेतसां सुखं कः प्राप्नोति सः एव सुखं प्राप्नोति यस्य चित्तं शांतं भवति यः च संतोषरूपिणा अमृतेन तृप्तः भवति इच्छानां कदापि अन्तः न भवति चञ्चलेन मनसा जनः सदा अशान्तः भवति अतः संतोषः एव मनुष्यस्य परमं निधानं कथितं कुतस्तत् धनलुब्धानां इतश्च धावतां सुखं कः न लभते धनलुब्ध इतः ततः धावन् जनः सुखं न लभते धने सुखं नास्ति सुखं तु संतोषी जनः एव प्राप्नोति कथितम् एव संतोष एव पुरुषस्य परमं निधानं संतोषः परमं सुखं भावार्थः संतोषरूपिणा अमृतेन ये तृप्ताः ते एव सुखं प्राप्नुवन्ति इतः धावतां धनलुब्धानां कृते तु सुखं नास्ति अग्रिमः श्लोकः अस्ति अधमाधनम् इच्छन्ति धनं मानं च मध्यमः उत्तमामानम् इच्छन्ति मानो हि महतां धनं व्याख्या अधमाधनम् इच्छन्ति धनं मानं च मध्यमः के धनम् इच्छन्ति अधमः कथम् अधमा येन केन प्रकारेण केवलं धनं वाञ्छन्ति तेषां मते जीवनमूल्यानां किमपि महत्त्वं न वर्तते ते तु केवलं धनमिच्छन्ति मध्यमा किं वाञ्छन्ति मध्यमा धनं च मानं च उभे वाञ्छन्ति ते धनं तु वाञ्छन्ति किन्तु उचितेन प्रकारेण परिश्रमेण एव उत्तमाः केवलं मानमिच्छन्ति मानो हि महतां धनं किं महतां धनं तु केवलं सम्मानः भवति धनं तु नश्वरं भवति धनम् आगच्छति गच्छति च किन्तु जीवनं मूल्यानि सद्गुणाः सद्भावनाः च शाश्वताः गुणाः सन्ति उत्तमाः जनाः तु केवलं मानं वाञ्छन्ति भावार्थः अधमा केवलं धनम् इच्छन्ति मध्यमा धनं मानं च उभे वाञ्छन्ति किन्तु उत्तमजनानां कृते तु मानम् एव धनं वर्तते अतः तेषां कृते मानम् एव अमूल्यं धनम् अस्ति अग्रिमः श्लोकः अस्ति यः स्वाध्यायम् अधीते अब्दं विधिना नियतः शुचिः तस्य नित्यं क्षरत्येष पयोदधि घृतं मधु पदच्छेदः यः स्वाध्यायात् अधीते अब्दं विधिना नियतः शुचिः तस्य नित्यं क्षरति एषः पयः दधि घृतं मधु अन्वयः यः नियतः शुचिः विधिना अब्दं स्वाध्यायम् अधीते तस्य एव कृते एषः स्वाध्यायः नित्यं पयः दधिः घृतं मधु च क्षरति व्याख्या भवतः विचारे स्वाध्यायं कथं कुर्यात् स्वाध्यायं पवित्रं भूत्वा नियमपूर्वकं वर्षपर्यन्तं स्थिरे भूत्वा कुर्यात् वर्षपर्यन्तं स्थिरः भूत्वा कुर्यात् अत्र एषः कस्मै प्रयुक्तः एषः इति पदं स्वाध्याय इति कृते प्रयुक्तं तस्मै किं किं क्षरति यः स्वाध्यायं करोति तस्मै स्वाध्यायः दुग्धं दधि घृत मधु च सदा क्षरति अर्थात् ददाति तस्य गृहे स्वास्थ्यवर्धकानां पदार्थानां कदापि अभावः न जायते स्वाध्यायविषये अन्यत्र अपि वर्णितं विद्यया स्फीयते ज्ञानं ज्ञानात्तत्त्वनिदर्शनं दृष्टतत्त्वो विनीतात्मा सर्वार्थस्य च भाजनम्
एवमेव स्वाध्यायात् मा प्रमदः इति तैत्तिरीय उपनिषदि कथितं। भावार्थः, यः नियमपूर्वकं पवित्रं भूत्वा सद्ग्रन्थानाम् अध्ययनं करोति तस्य कृते स्वाध्यायवर्धकानां पदार्थानां सदा उपलब्धिः जायते। इदानीं वाचः मनसः च शुद्धतायाः विषये सप्तमं श्लोकं पठामः। यस्य वाङ्मनसि शुद्धे सम्यक् गुप्ते च सर्वदा स वै सर्वम् अवाप्नोति वेदान्तोपगतं फलम्। पदच्छेदः, यस्य वाङ्मनसि शुद्धे सम्यक् गुप्ते च सर्वदा स वै सर्वम् अवाप्नोति वेदान्तोपगतं फलम्। अन्वयः, यस्य वाङ्मनसि शुद्धे सर्वदा च सम्यक् गुप्ते स वै सर्वं वेदान्तोपगतं फलम् अवाप्नोति। व्याख्या, वाङ्मनसि कथं भवेताम्? वाङ्मनसि शुद्धे सम्यक् गुप्ते च भवेताम्। वाङ्मनसि शुद्धे इत्यस्य कः अभिप्रायः? वाक् तपः तु सर्वोत्तमं तपः कथ्यते। जनः सदा प्रियं सत्यं वदेत्, मितभाषी च भवेत्, तस्य मनः च शुद्धं भवेत्। सम्यक् गुप्ते इत्यस्य कः अभिप्रायः? वाक् मनः च सुनियन्त्रितं कुर्यात्। शुद्धवाङ्मनोयुक्तः जनः किम् अवाप्नोति? सः धर्म अर्थ काम मोक्षरूपं सर्वं फलम् अवाप्नोति। भावार्थः, यस्य वाक् मनः च शुद्धे नियन्त्रिते च सः वेदान्तशास्त्रे वर्णितं फलम् आप्नोति। केचित् विपरीतार्थकः शब्दः अपि आगतः। विपरीतार्थकः शब्दः एवं सन्ति, शुद्धम् अशुद्धं सर्वदा यदा कदा, गुप्तम् अगुप्तम् आप्नोति ददाति। भाषाविस्तारः, प्रियशिक्षार्थिन्, संस्कृते त्रीणि लिङ्गानि भवन्ति, पुल्लिङ्गं स्त्रीलिङ्गं नपुंसकलिङ्गं च। अत्र पाठे प्रयुक्तानाम् अकारान्तपुल्लिङ्गशब्दानाम् अकारान्तनपुंसकलिङ्गशब्दानां रूपाणि दीयन्ते। अकारान्तपुल्लिङ्गशब्दः यथा देववत्, देवशब्दः। प्रथमाविभक्ति देवः देवौ देवाः, द्वितीयाविभक्ति देवं देवौ देवान्। एवमेव अकारान्तनपुंसकलिङ्गशब्दानां रूपाणि फलवत् चलन्ति। फलशब्दः एकवचनं द्विवचनं बहुवचनम्। अत्र प्रथमाविभक्ति फलं फले फलानि, द्वितीयाविभक्ति फलं फले फलानि। विशेष, एवमेव दान घृत पुष्पादिशब्दानां रूपाणि भवन्ति। प्रियशिक्षार्थिन्, आशा क्रियते यत् जीवनसन्देशः इति पाठः भवतां कृते लाभदायकः स्यात्। मत्पक्षतः युष्माकम् उज्ज्वलभविष्याय अनेकाः शुभकामनाः। नमस्ते।